सर्वदेवकृत श्रीलक्ष्मीस्तोत्रम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपेश्च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यञ्च निष्फलं सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यदि देवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वञ्च क्षीरोदे सिन्धुकन्यका स्वगे स्वर्गलक्ष्मी स्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीः देवदेवी सरस्वती गङ्गा च तुलसीवञ्च सावित्री ब्रह्मलोकतः कृष्णप्राणादिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वञ्च बृन्दावने वने कृष्णप्रिया त्वं बाण्डीरे चन्द्राचन्दन कानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेहे गृहलक्ष्मी गृहे गृहे इत्युक्त्वा देवताः सर्वां मुनयो मनवस्तथा रुरुदुर्नः म्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामति सुप्रियावदीनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्यं युक्तश्च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्य भ्रष्ट लभते श्रियं हतबन्धुर्भेद्वन्द्वं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठा च लभेत् ध्रुवं सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुह्यत्पदम् इति सर्वदेवकृतलक्ष्मीस्तोत्रसम्पूर्णम्।